गणानान्त्वा गणपतिगं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रृण्वन्नोतिभिस्सीदसादनम् ॐ श्रीमहागणपतये नमः। अस्य श्रीरुद्राध्याजप्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप् छन्दः शङ्कर्षणमूर्तिस्वरूपो जोऽसावादित्यः परमपुरुषः सजेष रुद्रो देवता। नमः शिवाजेति बीजम्, शिवतराजेति शक्तिः, नीलग्रीवाजेति कीलकम्। साम्ब परमेश्वर प्रसाद सिद्ध्यर्थे जपे विनियोगः। अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरूढुपशबन्धात्मने अनामिकाभ्यां नमः। ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः। सर्वकृत्वात्मने करतलकरवृष्ठाभ्यां नमः। अग्निहोत्रात्मने हृदजाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखाजै वषटे। निरूढुपशबन्धात्मने कवचाजघुम्। ज्योतिष्टोमात्मने नेत्रत्रजाय बौषट्। सर्वकृत्वात्मने अस्त्राय भट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम् आपातालभस्थलान्तभुवनब्रह्माण्डमाभिस्फुरज्योतिष्टाडिकलिङ्ग मौलिबिलसत्पूर्णेन्दुवान्तामृतैः। अस्तोकाप्लुतमेकमीशमिनिशम् रुद्रानुवाकाम् जपम्। ध्याजे दीप्सितसिद्धजे ध्रुवपदम् विप्रोभिषिञ्चेच्छिवम्। ब्रह्माण्डव्याप्तदेहाभसिधिमरुचाभासमाना भुजङ्गैः। कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः। त्रिक्षा रुद्राक्षमाला विलसितहृदजाः शाम्भवा मूर्तिभेदाः। रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानप्रयच्छन्तु सौख्यम्। सञ्चमे मजश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सोश्च मे प्रसूश्च मे शीलं च मे लजश्च मृतं च मे मृतं च मे अयक्ष्मं च मे नामजश्च मे जीवातुश्च मे दीर्घायुत्वं च मे रमित्तं च मे भजं च मे सुखं च मे शगनं च मे सुषा च मे सुदिनं च मे। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यवभूतो दैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यातयिषः शिवतमा शिवम् बभूवते धनुः। शिवाशरव्या जातवतजानो रुद्रमृडजा। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तजानस्तनुभाषं तमजा गिरिशन्ताभिचाकशीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रताम् कुरु पाहि गुंसीः पुरुषं जगते। शिवेन वचसा त्वा गिरिशाच्छावदावसि। यथा नः सर्वविज्जगदयक्ष्मगुं सुमना असते। अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषग्। अहीगिश्च सर्वा अञ्जम्भयन् सर्वाश्च जातु धान्यः। असौ यस्ताम्रो अरुणभुत बभ्रः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्तजो वैशागुं हेण जीमहे। असौ यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वाभूतानि सदृष्टो मृडजातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः। प्रमुञ्च धन्वनस्त्वमुभयो रात्निजोर्ज्या। याश्च ते हस्तजिषमः पराता भगवो वप। अवतत्य धनुस्त्वगुं सहस्राक्षसतेषु धे। निशीर्यशल्यानां मुखा शिवो नः सुमना भव। विद्यं धनुः कपर्दिनो विशल्यो बाणवागुम् उत। अनेशं नस्येषव आभुरस्य निषङ्गतिः।
याते हेतिर्मे ढुट्टम हस्ते बभूव ते धनः तजास्मान् विश्वतस्त्वमयक्ष्मजा परिभुजा नमस्ते अस्त्वाजुधा जाना तताज धृष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् मृणक्तु विश्वतः अथो जयुषुधिस्तवारे अस्मन्निधेहिताम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमः हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराजद्वि श्रीमते वचीनाम् पतये नमो नमो बभ्रुजाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशाजोपवीचिने पुष्टानाम् पतये नमो नमो भवस्य घेत्यै जगताम् पतये नमो नमो रुद्राजातताविने क्षेत्राणाम् पतये नमो नमः सूताय हञ्चाय वनानाम् पतये नमो नमो रोहिताजस्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय यक्षाणाम् पतये नमो नमो वारिवस्कृताय औषधीनाम् पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पत्तीनाम् पतये नमो नमः कृत्स्नभीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमो निषङ्गिण यिषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमः सृगाभिभ्यो जिघागुम् सद्भ्यो वट्टताम् पतये नमो नमो सिमद्भ्यो नक्तम् प्रकृन्तानाम् पतये नमो नमो मुष्णीषिणे गिरिजराजकुलुञ्चानाम् पतये नमो नम यिषुमद्भ्यो धन्वाभिभ्यष्टवो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यष्टवो नमो नम आयच्छद्भ्यो विसृजद्भ्यष्टवो नमो नमो स्यद्भ्यो विद्यद्भ्यष्टवो नमो नम आसीनेभ्यः सजानेभ्यष्टवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यष्टवो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यष्टवो नमो नमो अश्वेभ्योऽश्वपतिभ्यष्टवो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यष्टवो नमो नम भुगणाभ्यस्तृगुंहतिभ्यष्टवो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यष्टवो नमो नमो व्रातेभ्यो व्रातपतिभ्यष्टवो नमो नमो गणेभ्यो गणपतिभ्यष्टवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यष्टवो नमो नमो महद्भ्यः क्षुल्लकेभ्यष्टवो नमो नमो रथिभ्यो रथेभ्यष्टवो नमो नमो रथेभ्यो रथपतिभ्यष्टवो नमो नमः सेनाभ्यस्तेनानिभ्यष्टवो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यष्टवो नमो नमस्तक्षभ्यो रथकारेभ्यष्टवो नमो नमः कुलालेभ्यः कर्मारेभ्यष्टवो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यष्टवो नमो नम यजुषकृद्भ्यो धर्मकृद्भ्यष्टवो नमो नमो मृगजुभ्यश्वनिभ्यष्टवो नमो नमः स्वभ्यश्वपतिभ्यष्टवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीव श्रितिकण्ठाय च नमः कवर्दिने च द्युप्तकेशाय च नमः सहस्राक्षाय च शतधम्बने च नमो गिरिजाय च जिभिभिट्टाय च नमो वेणुट्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वृषीयसे च नमो वृद्धाय च संवृध्वने च नमो इयाय च प्रथमाय च नमः आशवे च धिराय च नम शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नम स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च गर्भाय च नमो जघन्याय च बुध्नियाय च नमः सोऽभ्याय च प्रतिसद्याय च नमो
व्याय च क्षेम्याय च नमो वरुण्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमस्तवाय च प्रतिष्ठवाय च नमः आजुषेण चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च मनोजिने च नमो ने च गवजिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो गिणेचेषु धिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुदम्बने च नमः श्रुत्य पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैसन्तकूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय मयीध्रियाय च तप्याय च नमो वात्याय च रेड्भ्याय च नमो वास्तव्याय च वास्तुभाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे बधाय च दूरे बधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्तानाय नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयस्कराय च शिवाय च शिवतराय च नमस्तीर्थ्याय च कुल्याय च नमः पार्याय च नमः प्रदर णाय चोत्तरणाय च नमः आथार्याय चालाद्याय च नमः षट्प्याय च वेण्याय च नमः सिगत्याय च प्रभाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये मोगोष्ठ्याय च गृह्याय च नमः स्थल्याय च गेह्याय च नमः काट्याय च गह्वरेट्टाय च नमो हृदयाय च निवेट्याय च नमः पागुंसव्याय च रजस्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सोम्याय च नमः पर्याय च पर्णसद्याय च नमो उपगुरमाणाय चाभिघ्रते च नमः आक्षिदते च प्रक्षिदते च नमो वैचिरिकेभ्यो देवानागुं हृदयेभ्यो नमो क्षीणकेभ्यो नमो विजन्मत्केभ्यो नमः आनिर्गतेभ्यो नमः आमीभत्केभ्यः द्रापे अन्धसत्पते दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मारोभो येषाम् किञ्चनामवते याते रुद्रशिवातनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तदानो मृडजीवसे इमागुम् रुद्राय तमसे कवर्दिने क्षयद्वीराज प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो वजस्कृधि क्षयद्वीराज नमसा विधेमते यच्छञ्चयोश्च मनुराजजे पिता तदस्यामतमरुद्र प्रणीतौ मानमहान्तमुतमान अद्भगम् मानभुक्षन्तमुतमानभुक्षितम् मानवधीः पितरम् मोतमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन जेमान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितोऽवधीर्ह विष्मन्तो नमसा विधेमते आरात्ते गोघ्नबुधपूरुषघ्ने क्षयद्वीराज सुम्रमस्तेते अस्तु रक्षा च न अधितदेव ब्रोच्यधातरश्चर्मजच्छद्विवर्षाः स्तुहिष्टुतम् गर्त सदञ्जुमानम् मृगन्न भीमुपमहत्नमुग्रम् निभवन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तुमरित्वेषस्य दुर्मदिनघाजो अवस्थिरा मघवद्भ्यस्तरुष्टमेढ्वस्तोकाजतनजाज वृणज मेढुट्टमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधम् निधा जगृत्यम् वसानाचरपिनाकम् बिभ्रदागिः विकिरिद विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतजोऽन्यमस्मन्निभवन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः प्राचीना मुखाकृति सहस्राणि सहस्रजोजे रुद्राधिभूम्याम् तेषागुम् सहस्रजो जने वधम् वानिदम्बसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भव अधि नीलग्रीवाश्चितिकण्ठा सर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगुम् रुद्रामुपश्रिताः
ये वृक्षेषु सस्मिन्दरा नीलग्रीवाभिलोहिताः ये भूतानामधिपतजो विशिखासः कपर्दिनः ये अन्येषु विभिद्यन्ति पात्रेषु पिबतो जनान् ये पथाम्बसि रक्षजैलभृदा जभ्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूजागुंसश्च दिशो रुद्रावितस्थिरे तेषागुंसहस्तजो जने वधं वा नितन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिविदेशामन्नं वातो शमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचेर्दशोदीचे दशोर्ध्वास्तेभ्यो नमस्ते नो मृणजन्तु तेजन्भिट्पोजश्च नो वेष्टितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं वृष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीरमावृतात् यो रुद्रो अग्नौ यो अप्सुजवोषधीषु यो रुद्रो विश्वा भुवना विभेद तस्मै राजनमो अस्तु तमुष्टघियस्पिषत्सुधन्वाजो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशौ मनसाय रुद्रन्नमो विद्देववसूनन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमरचरः एते सहस्रमयुधं पाशा मृत्यो मर्त्याजघन्तवे तान् यज्ञस्य माजजा सर्वानव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां गन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्याजस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सौराष्ट्रदेशे विशदे तिरम्ये ज्योतिर्मयं चन्द्रकलावतंसम् भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये श्रीशैलशृङ्गे विबुधादिसङ्गे तुलाद्रितुङ्गेऽपि मुदा वसन्तम् तमर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुम् अवन्तिकायां लीलावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशम् कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मातृपुरे वसन्तम् ओङ्कारमीशं शिवमेकमीडे पूर्वोत्तरे प्रज्वलिका निधाने सदा वसन्तं गिरिजासमेतम् सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि यामे सदङ्गे नगरे तिरम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये महाद्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैः यक्षमहोरगाढ्यैः केदारमीशं शिवमेकमीडे सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पादकमाशुनाशं प्रयातितं त्र्यम्बकमीशमीडे सुताम्रवर्णी जलराशियोगे निबध्य सेतुं विशिखैरसङ्ख्यैः श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि यण्डागिनी शाकिनिकासमाजे निषेव्यमानं पिशिकाशनैश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये इलापुरे रम्यविशालकेऽस्मिन् समुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं घृष्णेश्वराख्यं शरणं प्रपद्ये ज्योतिर्मयद्वादशलिङ्गकानां शिवात्मनां प्रोक्तमिदं क्रमेण
स्तोत्रं पठित्वा मनुजादिभक्त्या फलं ददालोक्य निजं भजे च। ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलभाषितशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गम् कामदहं करुणाकरलिङ्गम् रावणदर्पविनाशनलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् सर्वसुगन्धिसुलेपितलिङ्गम् बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् कनकमहामणिभूषितलिङ्गम् फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गम् पङ्कजहारसुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् देवगणार्चितसेवितलिङ्गम् वानवर्भक्तिप्रवेशकलिङ्गम् दिनकरकोटिप्रभाकरलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गम् सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गम् सुरवनपुष्पसदार्चितलिङ्गम् परात्परं परमात्मकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम्। ॐ मर्तरोगशिरोपरिस्थितनृत्यमानपदाम्बुजम् भक्तचिन्तितसिद्धिदानविचक्षणम् कमलेक्षणम् भुक्तिमुक्तिफलप्रदम् भुवि पद्मजाच्युतपूजितम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् विद्धतप्रियमर्चितम् कृतकृच्छ्रतीव्रतपोव्रतैः मुक्तिकामिभिराश्रितैर्मुहुर्मुनिभिहृद्दृढमानसैः मुक्तिदम् निजपादपङ्गजसक्तमानसयोगिनाम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् कृत्तदक्षमखाधिपम् वरवीरभद्रगणेन वै यक्षराक्षसमत्यकिन्नरदेवपन्नकवन्दितम् रत्नभुक्कणनाथ भ्रमराचिताङ्घ्रिसरोरुहम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् नक्तनाथकलाधरम् न गजापयोधरमण्डल लिप्तचन्दनपङ्गकुङ्कुममुद्रितामलविग्रहम् शक्तिमन्दमशेषसृष्टिविदानकेशकलम् प्रभुम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् रक्तनीरजतुल्यपादपयोजसन्मणिनूपुरम् बन्धनत्रयभेदपेशलपङ्गजाक्षशिलीमुखम् हेमशैलशरासनम् पृथुचिञ्चिनीकृतदक्षकम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् यः पटेच्छ दिने दिने स्थलपञ्चरत्नमुमापते प्रातवे मया कृतम् निखिला चतूलमनोनलम् तस्य पुत्रकलत्रमित्रदनादिसन्तु कृपाबलात् ते महेश्वर शङ्करा किल विश्वनायक शाश्वत। शाम्भेयगौराब्धशरीरकायै कर्पूरगौराब्धशरीरकाय दम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय।
कस्तूरिका कुङ्कुमचर्चितायै सितारजः पुञ्जविचर्चिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय जनत्वनकङ्कणनूपुरायै पादाब्जराजफणिनूपुराय हेमाङ्गदायै च भुजङ्गदाय नमः शिवायै च नमः शिवाय विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय मन्दारमालाकलितालकायै कपालमालाङ्गितगन्धराय विद्याम्बरायै च दिगम्बराय नमः शिवायै च नमः शिवाय अम्रोदरश्यामलकुन्तलायै तटित्प्रभाताम्रजटाधराय निलीश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपञ्चसृष्ट्युन्मुखलास्यकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगते कवित्रे नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै स्फुरन्महापन्नकभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवायै च नमः शिवाय एतत्पठेदष्टकमिकदम्यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालम् भूयात् सदा तस्य समस्तसिद्धिः। कल्याणमूर्तिम् कनकाद्रिचापम् कान्तासमाक्रान्तनिजार्दलेहम् कालान्तकम् कावलिपुम् पुरारिम् चिदम्बरेशम् हृदि भावयामि विश्वादिकम् विष्णुमुखैरुपास्यम् त्रिलोचनम् चन्द्रकलावतंसम् उमापतिम् पापहरम् प्रशान्तम् चिदम्बरेशम् हृदि भावयामि विश्वेश्वरम् नित्यमनन्तरूपम् वारेन्दुचूडम् सुरवन्द्यपादम् पतिम् पशूनाम् हृदि सन्निविष्टम् चिदम्बरेशम् हृदि भावयामि विशालनेत्रम् परिपूर्णगात्रम् गौरीकलत्रम् सुरवैरिशत्रुम् कुबेरमित्रम् जगदेकपात्रम् चिदम्बरेशम् हृदि भावयामि कैलासवासम् जगतामधीशम् मुरारिमित्रम् पुरुहूतवन्द्यम् महेशमूर्तिम् सुरसेव्यमानम् चिदम्बरेशम् हृदि भावयामि कर्पूरगात्रम् कमनीयपात्रम् कंसारिमित्रम् कमलेन्दुवक्त्रम् कन्दर्पशत्रुम् कमलेशमित्रम् चिदम्बरेशम् हृदि भावयामि त्वमेव बन्धुस्त्वयि भाति सर्वम् अनेकरूपम् परमन्त्रमेकम् पिनाकपाणिम् भयनाशहेतुम् चिदम्बरेशम् हृदि भावयामि कृपासमुद्रम् सुमुखम् त्रिनेत्रम् जटाधरम् पार्वतिवामभागम् सदाशिवम् रुद्रमनन्तरूपम् चिदम्बरेशम् हृदि भावयामि
श्रीमदात्मने गुणैक सिन्धवे नमः शिवाय धामलेशधूतकोकबन्धवे नमः शिवाय नाम शोषितानमद्भवान्धवे नमः शिवाय पामरेतर प्रधानबन्धवे नमः शिवाय कालभीत विप्रबाल पालते नमः शिवाय शूल भिन्न दुष्ट दक्ष पालते नमः शिवाय मूल कारणाय काल कालते नमः शिवाय पालयाधुना दयाल वालते नमः शिवाय इष्टवस्तु मुख्यदान हेतवे नमः शिवाय दुष्टदैत्य वंशधूमकेतवे नमः शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपदद्रिभेदटङ्कहस्तते नमः शिवाय पापहारि दिव्यसिन्धुमस्तते नमः शिवाय पापहारिनेलसन्नमस्तते नमः शिवाय शापदोषखण्डन प्रशस्तते नमः शिवाय व्योमकेश दिव्यभव्यरूपते नमः शिवाय हेममेदिनीधरेन्द्रचापते नमः शिवाय नाममात्रदग्धसर्वपापते नमः शिवाय कामनैकदानहृद्दुरापते नमः शिवाय ब्रह्ममस्तकावलीनिबद्धते नमः शिवाय जिह्मकेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय जिह्मकालदेहदत्तबद्धते नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजायमानशर्मणे नमः शिवाय हेमकान्तिचाकचक्यवर्मणे नमः शिवाय सामजासुराङ्गलब्धचर्मणे नमः शिवाय जन्ममृत्युघोरदुःखहारिणे नमः शिवाय चिन्मयैकरूपदेहधारिणे नमः शिवाय मन्मनोरथावमूर्तिकारिणे नमः शिवाय सन्मनोगदाय कामवैरिणे नमः शिवाय यक्षराजबन्धवेदयालवे नमः शिवाय दक्षपाणिशोभिकाञ्जनालवे नमः शिवाय पक्षिराजवाघगृच्छयालवे नमः शिवाय अक्षिपालवेदपूततालवे नमः शिवाय दक्षहस्तनिष्ठजातवेदसे नमः शिवाय यक्षरात्मने नमद्बिडौजसे नमः शिवाय दीक्षितप्रकाशितात्मतेजसे नमः शिवाय वुक्षराजवागते सदाङ्गते नमः शिवाय राजताचलेन्द्रसानुवासिने नमः शिवाय राजमाननित्यमन्दहासिने नमः शिवाय राजकोरकावतंसभासिने नमः शिवाय राजराजमित्रताप्रकाशिने नमः शिवाय दीनमानबालिकामधेनवे नमः शिवाय सूनबानदाघकृत्कृशानवे नमः शिवाय स्वानुरागभक्तरत्नसानवे नमः शिवाय दानबान्धकारचण्डभानवे नमः शिवाय सर्वमङ्गलाकुचाग्रशायिने नमः शिवाय सर्वदेवतागनादिशायिने नमः शिवाय पूर्वदेवनाशसंविधायिने नमः शिवाय सर्वमन्मनोजभङ्गदायिने नमः शिवाय स्तोकभक्तितोऽपि भक्तपोषिने नमः शिवाय माकरन्दसारवर्षिभाषिने नमः शिवाय एकबिल्वदानतोऽपि तोषिने नमः शिवाय नैकजन्मपापजालशोषिने नमः शिवाय सर्वजीवरक्षणैकशीलिने नमः शिवाय पार्वतीप्रियाय भक्तपालिने नमः शिवाय दुर्विदग्धदैत्यसैन्यधारिणे नमः शिवाय सर्वरीशधारिणे कपालिने नमः शिवाय
पाहि मामु मामनोज्ञ देहते नमः शिवाय देहि मे वरं सिताद्रिगेहते नमः शिवाय मोहितर्षि कामिनी समूहते नमः शिवाय स्वेहित प्रसन्न कामदोगते नमः शिवाय मङ्गलप्रदाय गोतुरङ्गते नमः शिवाय गङ्गयातरङ्गितोत्तमाङ्गते नमः शिवाय सङ्गरप्रवृत्तवैरिभङ्गते नमः शिवाय अङ्गजारयेकरे कुरङ्गते नमः शिवाय ईहितक्षणप्रदानहेतवे नमः शिवाय आहिताग्निपालकोक्षकेतवे नमः शिवाय देहकान्तिधूतरौप्यधातवे नमः शिवाय गेहदुःखपुञ्जधूमकेतवे नमः शिवाय त्र्यक्षदीनसत्कृपाकटाक्षते नमः शिवाय दक्षसप्ततन्दुनाशदक्षते नमः शिवाय वृक्षराजभानुपावकाक्षते नमः शिवाय रक्षमां प्रपन्नमात्ररक्षते नमः शिवाय न्यङ्गुपानये शिवङ्कराय ते नमः शिवाय सङ्कटाब्धितीर्णकिङ्कराय ते नमः शिवाय पङ्कभीषिताभयङ्कराय ते नमः शिवाय पङ्कजाननाय शङ्कराय ते नमः शिवाय कर्मपाशनाशनीलकण्ठते नमः शिवाय शर्मदाय नर्यभस्मकण्ठते नमः शिवाय निर्ममर्षिसेवितोपकण्ठते नमः शिवाय कुर्महेण तीर्णमद्विकुण्ठते नमः शिवाय विष्टपाधिपाय नम्रविष्णवे नमः शिवाय शिष्टविप्रहृद्गुहाचरिष्णवे नमः शिवाय इष्टवस्तुनित्यतुष्टजिष्णवे नमः शिवाय कष्टनाशनाय लोकजिष्णवे नमः शिवाय अप्रमेय दिव्यशुक्रभावते नमः शिवाय सत्प्रपन्नरक्षणस्वभावते नमः शिवाय स्वप्रकाशनिस्तुलानुभावते नमः शिवाय विप्रडिम्भदर्शनाद्रिभावते नमः शिवाय सेवकाय मे मृडप्रसीदते नमः शिवाय भावलभ्यतावगप्रसादते नमः शिवाय पावकाक्षदेव पूज्यपादते नमः शिवाय तावकाङ्घ्रिभक्तदत्तमोदते नमः शिवाय भुक्तिमुक्तिदिव्यभोगदायिने नमः शिवाय शक्तिकल्पितप्रपञ्चभागिने नमः शिवाय भक्तसङ्कटापहारयोगिने नमः शिवाय युक्तसन्मनोसरोजयोगिने नमः शिवाय अन्धकान्तकाय पापहारिणे नमः शिवाय शन्तमाय दन्तिचर्मधारिणे नमः शिवाय सन्तताश्रितव्यथाविदारिणे नमः शिवाय जन्तुजातनित्यसौख्यकारिणे नमः शिवाय शूलिने नमो नमः कपालिने नमः शिवाय पालिने विरिञ्जितुण्डमालिने नमः शिवाय लीलिने विशेषरुण्डमालिने नमः शिवाय शीलिने नमः प्रपुण्यसारिने नमः शिवाय शिवपञ्चाक्षरमुद्रा चतुष्पदोल्लासपद्यमणिघटिता नक्षत्रमालिकामिह ददधुपकण्ठं नरो भवेत् सोमः। ॐ अरुणाचलेश्वराय नमः। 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 ॐ
अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। देवराजसेव्यमानपावनाङ्घ्रिपङ्कजम् व्यालयज्ञसूत्रमिन्दुशेखरम् कृपाकरम् नारदादिजोगिवृन्दवन्दितम् दिगम्बरम् काशिकापुराधिनाथकालभैरवम् भजे। भानुकोटिभास्वरम् भवाब्धितारकम् परम् नीलकण्ठमीप्सितार्थदायकम् त्रिलोचनम् कालकालमम्बुजाक्षमक्षशूलमक्षरम् काशिकापुराधिनाथ कालभैरवम् भजे। शूलटङ्कपाशदण्डपाणिमादिकारणम् श्यामगायमादिदेवमक्षरम् निरामयम् भीमविक्रमम् प्रभुम् विचित्रताण्डवप्रियम् काशिकापुराधिनाथ कालभैरवम् भजे। भुक्तिमुक्तिदायकम् प्रशस्तचारुविग्रहम् भक्तवत्सलम् स्थितम् समस्तलोकविग्रहम् निक्वणल्मनोज्ञ हेम किङ्किनीलसत्कटिम् काशिकापुराधिनाथ कालभैरवम् भजे। धर्मसेतुपालकम् त्वधर्ममार्गनाशकम् कर्मपाशमोचकम् सुशर्मदायकम् विभुम् स्वर्णवर्णशेषपाशशोभिताम् कमण्डलम् काशिकापुराधिनाथ कालभैरवम् भजे।
अत्नपादुका प्रभाभिरामपादयुग्मकम् नित्यमद्वितीयमिष्टदैवतम् निरञ्जनम् मृत्युदर्पनाशनम् करालधम् त्रमोचनम् काशिकापुराधिनाथ कालभैरवम् भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिम् दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकम् कपालमालिगन्धरम् काशिकापुराधिनाथ कालभैरवम् भजे भूतसङ्गनायकम् विलालकीर्तिदायकम् काशीवासलोकपुण्यपापशोधकम् विभुम् नीतिमार्गकोविदम् पुरातनम् जगत्पतिम् काशिकापुराधिनाथ कालभैरवम् भजे कालभैरवाष्टकम् पठन्ति ये मनोहरम् ज्ञानमुक्तिसाधनम् विचित्रपुण्यवर्धनम् शोकमोहदैन्यलोभकोपतापनाशनम् ते प्रजान्ति कालभैरवाङ्घ्रिसन्निधिम् ध्रुवम् ते प्रजान्ति कालभैरवाङ्घ्रिसन्निधिम् ध्रुवम् शम्भो महादेव देव शिव शम्भो महादेव देवेश शम्भो शम्भो महादेव देव फालावनम् रत्किरीटम् फालनेत्रार्चिषा दग्धपञ्चेषु कीटम् शूलाहतारातिकूटम् शुद्धमर्देन्दुचूडम् भजे मार्गबन्धुम् शम्भो महादेव देव शिव शम्भो महादेव देवेश शम्भो शम्भो महादेव देव अङ्गे विराजद्भुजङ्गम् अभ्रगङ्गातरङ्गाभिरामोत्तमाङ्गम् ओङ्कारवाटीकुरङ्गम् सिद्धसंसेविताङ्घ्रिम् भजे मार्गबन्धुम् शम्भो महादेव देव शिव शम्भो महादेव देवेश शम्भो शम्भो महादेव देव नित्यम् चिदानन्दरूपम् निन्हुताशेष लोकेश वैरिप्रदापम् कार्तस्वरागेन्द्रचापम् कृत्तिवासम् भजे दिव्यसन्मार्गबन्धुम् शम्भो महादेव देव शिव शम्भो महादेव देवेश शम्भो शम्भो महादेव देव कन्दर्पदर्पग्नमीशम् कालकण्ठम् महेशम् महाव्योमकेशम् कुन्दापदन्तम् सुरेशम् कोटिसूर्यप्रकाशम् भजे मार्गबन्धुम् शम्भो महादेव देव शिव शम्भो महादेव देवेश शम्भो शम्भो महादेव देव मन्दारभूतेरुदारम् मन्तरागेन्द्रसारम् महागौर्यदूरम् सिन्धूरदूरप्रचारम् सिन्धुराजातिधीरम् भजे मार्गबन्धुम् शम्भो महादेव देव शिव शम्भो महादेव देवेश शम्भो शम्भो महादेव देव अप्पय्य यजेन्द्रगीतम् स्तोत्रराजम् पठेद्यस्तु भक्त्या प्रयाणे तस्यार्थसिद्धिम् विदत्ते मार्गमध्ये भयम् चाशुतोषी महेशः शम्भो महादेव देव शिव शम्भो महादेव देवेश शम्भो शम्भो महादेव देव त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् अथ महामृत्युञ्जयस्तोत्रम् अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थम् सकलैश्वर्यप्राप्त्यर्थम् च जपे विनियोगः ध्यानम्
चन्द्रार्काग्निविलोचनम् स्मितमुखम् पद्मद्वयान्तस्थितम् मुद्रावाशमृगाक्षसूत्रविलसत्पाणिम् हिमांशुप्रभम् कोटीन्द्रप्रगलत्सुधाप्लुततनुम् हारादिभूषोज्ज्वलम् कान्तम् विश्वविमोहनम् पशुपतिम् मृत्युञ्जयम् भावये रुद्रम् पशुपतिम् स्थानम् नीलकण्ठमुमापतिम् नमामि शिरसा देवम् इन्द्रो मृत्युः करिष्यति नीलकण्ठम् कालमूर्तिम् कालज्ञम् कालनाशनम् नमामि शिरसा देवम् इन्द्रो मृत्युः करिष्यति नीलकण्ठम् विरूपाक्षम् निर्मलम् निलयप्रभम् नमामि शिरसा देवम् किम्नो मृत्युः करिष्यति वामदेवम् महादेवम् लोकनाथम् जगद्गुरुम् नमामि शिरसा देवम् किम्नो मृत्युः करिष्यति देवदेवम् जगन्नाथम् देवेशम् वृषभध्वजम् नमामि शिरसा देवम् किम्नो मृत्युः करिष्यति गङ्गाधरम् महादेवम् सर्वाभरणभूषितम् नमामि शिरसा देवम् किम् नो मृत्युः करिष्यति अनाथः परमानन्दम् कैवल्यपदगामिनम् नमामि शिरसा देवम् किम् नो मृत्युः करिष्यति स्वर्गापवर्गदातारम् सृष्टिस्थितिविनाशकम् नमामि शिरसा देवम् किम् नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारकर्तारमीश्वरम् गुरुम् नमामि शिरसा देवम् किम् नो मृत्युः करिष्यति मार्कण्डेयकृतम् स्तोत्रम् यः पठेच्छिवसन्निधौ तस्य मृत्युभयम् नास्ति नाग्निचोरभयम् क्वचित् शशावृत्तम् प्रकर्तव्यम् सङ्कटे कष्टनाशनम् शुचिर्भूत्वा पठेत् स्तोत्रम् सर्वसिद्धिप्रदायकम् मृत्युञ्जय महादेव त्राहि माम् शरणागतम् जन्म मृत्युजरारोगैः पीडितम् कर्म बन्धनैः तावकस्त्वद्गत प्राणस्त्वचितोऽहम् सदा मृड इति विज्ञाप्य देवेशम् त्र्यम्बकाख्यमनुम् जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनाम् पतये नमः। सह सहजम् Oh,
अजुं सहजुं सहजुं